आध्यात्मं
प्रणोति ओमिति ब्रह्मा ओमिति तगं सर्वं ओमिति अस्मभा अभ्यो श्रावयेत्या श्रावयन्ते ओमिति सामानि गायन्ते ओमिति शस्त्राणि सगुंसन्ते ओमित्यध्वर्यः प्रतिगणं प्रतिगणाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मणं प्रवक्षन्नाः ब्रह्मोपासनवानीति ब्रह्मैवोपाप्नोति स्वाध्याय प्रवचने सत्यञ्च स्वाध्याय प्रवचने च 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 विधयश्च स्वाध्याय प्रवचने च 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 सत्यमिति सत्यवचाराधिकरः हरितपो नित्यः पौरुषेशिः स्वाध्याय प्रवचने येनेति नाको मोद्गल्यः धितपस्तद्धितपः भ्रष्टं गिरेरिव समृतमस्मि अभिनगं च वर्चसं सुमेधामृतोक्षितः वेदानुवचनम् स्वाध्याय प्रवचनाभ्यां न प्रमदितव्यम् न प्रमदितव्यम् आचार्य देवो भव कर्माणि श्रद्धया ध्येयं अश्रद्धया ध्येयं श्रिया ध्येयं धिया ध्येयं धिया ध्येयं संविदा ध्येयं अथ यदि ते कर्मविचिकित्सा वा वृत्तविचिकित्सा वा स्यात् ब्राह्मणा ब्रह्मश्रियः युक्ता युक्ता यथा ते तत्र वर्तेरन् संवरणः इंद्रो बृहस्पतिः ब्रह्मणे देव प्रत्यक्षं ब्रह्मासि मृतमवादिशं सत्यमवादिशं ब्रह्ममावि शांति शांति ओम सहना भवतु सहना भुनक्तु वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति शांति ब्रह्मविदा आप्नोति वरं सत्यं ज्ञानमनन्तं ब्रह्म
तस्मादात्मन आकाशः सम्भूतः वायोरग्निः पृथिवी ओषधीभ्योऽन्नम् एष पुरुषो नरसमयः दक्षिणः पक्षः इदं पक्षम् इदं पक्षं श्लोको भवति पृथिवी तस्मात् सर्वौषधमुच्यते अन्नं ब्रह्मोपासते तस्मात् सर्वौषधमुच्यते नान्यन्नेन वर्धन्ते तस्मादन्नं तदुच्यत इति अन्योऽन्तरात्मा प्राणमयः एष पुरुषविध एव स्वयं पुरुषविदः ज्ञानो दक्षिणः पक्षः आकाश आत्मा तद्वेष श्लोको भवति मनस्याः बसवश्चये तस्मात् सर्वायुषमुच्यते प्राणं ब्रह्मोपासते तस्मात् सर्वायुषमुच्यते यः पूर्वस्य अन्योऽन्तर आत्मा मनोमयः एष पुरुषविध एव स्वयं पुरुषविधः दक्षिणः पक्षः आदेश आत्मा तदप्येष श्लोको भवति प्राप्यमनसा सह विभेति कदाचनेति यः पूर्वस्य अन्योऽन्तर आत्मा विज्ञानमयः एष पुरुषविध एव अन्वयं पुरुषविधः दक्षिणः पक्षः योग आत्मा तदप्येष श्लोको भवति कर्माणि तनुते ब्रह्मज्येष्ठमुपासते तस्माच्चेन्न प्रमाद्यते सर्वान् कामान् समश्नुत इति पूर्वस्य अन्योऽन्तर आत्मानन्दमयः एष पुरुषविध एव स्वयं पुरुषविधः दक्षिणः पक्षः आनन्द आत्मा तद्वेष श्लोको भवति सद्ब्रह्मेति वेदते अन्तमेनन्ततो विदुरिते यः पूर्वस्य उत विद्वानमं लोकं प्रेत्य आहो विद्वानमं लोकं प्रेत्य सोकामयता
कृतमुच्यत इति भयं गतो भवति तस्य भयं भवति तदप्येषश्लोको भवति विशोदति सूर्यः प्रत्यर्धावति पञ्चमहिते यं पृथिवी सर्वा विदस्य पूर्णास्य शतं मानुष आनन्दायस्य चाकामः तस्य एको देवगन्धर्वाणामानन्दः शतं देवगन्धर्वाणामानन्दः ोत्रियस्य जागामः तस्य एकाजानजानान् देवानामानन्दः ये शतमाजानजानान् देवानामानन्दः ये कर्मणा देवानभियन्ते ये शतं कर्म देवानां देवानामानन्दः ोत्रियस्य जागामः तस्य एक इन्द्रस्य नन्दः ये शतमिन्द्रस्य नन्दः ोत्रियस्य जागामः तस्य एकः प्रजापतेरानन्दः ये शतं प्रजापतेरानन्दः ोत्रियस्य जागामः तस्य मनोमयमात्मानमुपसंक्रामते एकमानन्दमयमात्मानमुपसंक्रामते निवर्तन्ते आनन्दं ब्रह्मणो विद्वान् एतकुम्भवापनतपति किमहं पापमकरममिति वै सरेते आत्मानग्गस्पृणते अन्नं
श्रोत्रं मनोवाचमिति नोवा इमानि भूतानि जायन्ते येन जातानि जीवन्ते प्रयन्तपि संविशन्ति तद्विजिज्ञासस्व तद्ब्रह्मेति तपोतप्यता अन्नं ब्रह्मेति व्यजाना अन्नाद्येव खल्विमानि भूतानि जायन्ते येन जातानि जीवन्ति अन्नं प्रयन्त्यपि संविशन्ति विज्ञाया पुनरेव वरुणं पितरमुपससार भगवो ब्रह्मेति ब्रह्मोवाचा ब्रह्म विजिज्ञासस्व ब्रह्मेति तपोतप्यता तपस्तत्त्वा प्राणो ब्रह्मेति व्यजाना अन्नाद्येव खल्विमानि भूतानि जायन्ते प्राणेन जातानि जीवन्ति प्राणं प्रयन्त्यपि संविशन्ति विज्ञाया पुनरेव वरुणं पितरमुपससार भगवो ब्रह्मेति ब्रह्मोवाचा ब्रह्म विजिज्ञासस्व ब्रह्मेति तपोतप्यता तपस्तत्त्वा नो ब्रह्मेति व्यजाना मनसो देव खल्विमानि भूतानि जायन्ते मनसा जातानि जीवन्ति मनत्रयन्तपि संविशन्ति विज्ञाया पुनरेव वरुणं पितरमुपससार भगवो ब्रह्मेति ब्रह्मोवाचा ब्रह्म विजिज्ञासस्व ब्रह्मेति तपोतप्यता तपस्तत्त्वा ज्ञानं ब्रह्मेति व्यजाना विज्ञानाद्येव खल्विमानि भूतानि जायन्ते ज्ञानेन जातानि जीवन्ति विज्ञानं प्रयन्त्यपि संविशन्ति विज्ञाया पुनरेव वरुणं पितरमुपससार भगवो ब्रह्मेति ब्रह्मोवाचा ब्रह्म विजिज्ञासस्व ब्रह्मेति तपोतप्यता तपस्तत्त्वा आनन्दो ब्रह्मेति व्यजाना अन्नाद्येव खल्विमानि भूतानि जायन्ते आनन्देन जातानि जीवन्ति आनन्दं प्रयन्त्यपि संविशन्ति प्रतिष्ठिता एवं वेद प्रतिष्ठति अन्नमानन्दादो भवति भवति प्रजया पशुभिर्ब्रह्मवक्षसेना प्राणो वा अन्नम् प्राणे शरीरं प्रतिष्ठितम् एतदन्नमन्ये प्रतिष्ठितम् अन्नमानन्नादो भवति व्रतम् ज्योतिरन्नादम् ज्योतिश्चाप्रतिष्ठिता य एतदन्नमन्ये प्रतिष्ठितम् वेद प्रतिष्ठति भवति प्रजया पशुभिर्ब्रह्मवक्षसेना भगवुर्वेद पृथिवीव अन्नम् श्रीरामाकाश प्रतिष्ठितः एतदन्नमन्ये प्रतिष्ठितम् अन्नवानन्नाथो भवति प्रजया पशुभिर्ब्रह्मवक्षसेना कंदरवसदो प्रत्यादक्षेता व्रतम् तस्माद्यया गया विधया भक्वन्नं प्राप्तया यस्मा अन्नमित्याचक्षते एतद्वै मुखतो अन्नगं राजम् मुखतोऽस्मा अन्नगं राक्षते एतद्वै मध्यतो अन्नगं राजम् मध्यतोऽस्मा अन्नगं राक्षते एतद्वा अन्ततो अन्नगं राजम् अन्ततोऽस्मा अन्नगं राक्षते य एवं वेद
यशसो गिरिजि नक्षत्रेषु प्रजातिरमृतमानन्द इत्युपस्थे सर्वमित्याचाशे तत्प्रतिष्ठेत्युपास्येत प्रतिष्ठावान् भवति तन्मः इत्युपास्येत महान् भवति तन्नम इत्युपास्येत मानवान् भवति तन्नम इत्युपास्येत मन्यन्ते स्मै कामाः तद्ब्रह्मेत्युपास्येत ब्रह्मवान् भवति तद्ब्रह्मणः परिमल इत्युपास्येत हर्येण म्रियन्ते विशन्तस्तभग्नाः हर्ये प्रिया भ्रातृव्याः यश्चायं पुरुषे यश्चासावादित्य जगद्बन्धिता तस्माल्लोकान् प्रेत्य एतमन्नमयमात्मानमुपसङ्क्रम्य एतं प्राणमयमात्मानमपसङ्क्रम्य एतमालोकमात्मानमुपसङ्क्रम्य एतं विज्ञानमयमात्मानमुपसङ्क्रम्य एतमानन्दमयमात्मानमुपसङ्क्रम्य लोकान् कामानि कामरूप्यनु सञ्चरन् Satu